श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। पञ्चत्वं जगते राज्ञी। पञ्चत्वं जगते राज्ञी। तारापि न भविष्यति। तारापि न भविष्यति। पञ्चत्वं जगते राज्ञी। पञ्चत्वं जगते राज्ञी। तारापि न भविष्यति। तारापि न भविष्यति। माता पित्रोर्विनाशेन। माता पित्रोर्विनाशेन। सुग्रीवव्यसनेन च। सुग्रीवव्यसनेन च। माता पित्रोर्विनाशेन। माता पित्रोर्विनाशेन। सुग्रीवव्यसनेन च। सुग्रीवव्यसनेन च। पञ्चत्वं जगते राज्ञी तारापि न भविष्यति। माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च। कुमारोऽप्यङ्गदः कस्मात्। कुमारोऽप्यङ्गदः कस्मात्। धारयिष्यति जीवितम्। धारयिष्यति जीवितम्। कुमारोऽप्यङ्गदः कस्मात्। कुमारोऽप्यङ्गदः कस्मात्। धारयिष्यति जीवितम्। धारयिष्यति जीवितम्। भर्तृजेन तु दुःखेन। भर्तृजेन तु दुःखेन। ह्यभिभूता वनौकसः। ह्यभिभूता वनौकसः। भर्तृजेन तु दुःखेन। भर्तृजेन तु दुःखेन। ह्यभिभूता वनौकसः। ह्यभिभूता वनौकसः। कुमारोऽप्यङ्गदः कस्मात् धारयिष्यति जीवितम्। भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः। शिरांस्यभिहनिष्यन्ति। शिरांस्यभिहनिष्यन्ति। तलैर्मुष्टिभिरेव च। तलैर्मुष्टिभिरेव च। शिरांस्यभिहनिष्यन्ति। शिरांस्यभिहनिष्यन्ति। तलैर्मुष्टिभिरेव च। तलैर्मुष्टिभिरेव च। सान्त्वेनानुप्रदानेन। सान्त्वेनानुप्रदानेन। मानेन च यशस्विना। मानेन च यशस्विना। सान्त्वेनानुप्रदानेन। सान्त्वेनानुप्रदानेन। मानेन च यशस्विना। मानेन च यशस्विना। शिरांस्यभिहनिष्यन्ति तलैर्मुष्टिभिरेव च। सान्त्वेनानुप्रदानेन मानेन च यशस्विना। लालिता कपिराजेन। लालिता कपिराजेन। प्राणांस्त्यक्ष्यन्ति वानराः। प्राणांस्त्यक्ष्यन्ति वानराः। लालिता कपिराजेन। लालिता कपिराजेन। प्राणांस्त्यक्ष्यन्ति वानराः। प्राणांस्त्यक्ष्यन्ति वानराः। न वनेषु न शैलेषु। न वनेषु न शैलेषु। न निरोधेषु वा पुनः। न निरोधेषु वा पुनः। न वनेषु न शैलेषु। न वनेषु न शैलेषु। न निरोधेषु वा पुनः। न निरोधेषु वा पुनः। लालिता कपिराजेन प्राणांस्त्यक्ष्यन्ति वानराः। न वनेषु न शैलेषु न निरोधेषु वा पुनः। क्रीडामनुभविष्यन्ति। क्रीडामनुभविष्यन्ति। समेत्य कपिकुञ्जराः। समेत्य कपिकुञ्जराः। क्रीडामनुभविष्यन्ति। क्रीडामनुभविष्यन्ति। समेत्य कपिकुञ्जराः। समेत्य कपिकुञ्जराः। सपुत्रधारा सामात्या। सपुत्रधारा सामात्या। भर्तृव्यसनपीडिताः। भर्तृव्यसनपीडिताः। सपुत्रधारा सामात्या। सपुत्रधारा सामात्या। भर्तृव्यसनपीडिताः। भर्तृव्यसनपीडिताः। क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः। सपुत्रधारा सामात्या भर्तृव्यसनपीडिताः। शैलाग्रेभ्यः पतिष्यन्ति। शैलाग्रेभ्यः पतिष्यन्ति। समेत्य विषमेषु च। समेत्य विषमेषु च। शैलाग्रेभ्यः पतिष्यन्ति। शैलाग्रेभ्यः पतिष्यन्ति। समेत्य विषमेषु च। समेत्य विषमेषु च। विषमुद्बन्धनं वापि। विषमुद्बन्धनं वापि। प्रवेशं ज्वलनस्य वा। प्रवेशं ज्वलनस्य वा। विषमुद्बन्धनं वापि। विषमुद्बन्धनं वापि। प्रवेशं ज्वलनस्य वा। प्रवेशं ज्वलनस्य वा। शैलाग्रेभ्यः पतिष्यन्ति समेत्य विषमेषु च। विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा। उपवासमथो शस्त्रम्। उपवासमतो शस्त्रम्। प्रचरिष्यन्ति वानराः। प्रचरिष्यन्ति वानराः। उपवासमथो शस्त्रम्। उपवासमतो शस्त्रम्। प्रचरिष्यन्ति वानराः। प्रचरिष्यन्ति वानराः। घोरमारोदनं मन्ये। घोरमारोदनं मन्ये। गते मयि भविष्यति। गते मयि भविष्यति। घोरमारोदनं मन्ये। घोरमारोदनं मन्ये। गते मयि भविष्यति। गते मयि भविष्यति। उपवासमतो शस्त्रम् प्रचरिष्यन्ति वानराः। घोरमारोदनं मन्ये गते मयि भविष्यति। इक्ष्वाकुकुलनाशश्च। इक्ष्वाकुकुलनाशश्च। नाशश्चैव वनौकसाम्। नाशश्चैव वनौकसाम्। इक्ष्वाकुकुलनाशश्च। इक्ष्वाकुकुलनाशश्च। नाशश्चैव वनौकसाम्। नाशश्चैव वनौकसाम्। सोऽहं नैव गमिष्यामि। सोऽहं नैव गमिष्यामि। किष्किन्धां नगरीमितः। किष्किन्धां नगरीमितः। सोऽहं नैव गमिष्यामि। सोऽहं नैव गमिष्यामि। किष्किन्धां नगरीमितः। किष्किन्धां नगरीमितः। इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसाम्। सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमितः। न च शक्ष्याम्यहं द्रष्टुम्। न च शक्ष्याम्यहं द्रष्टुम्। सुग्रीवं मैथिलीं विना। सुग्रीवं मैथिलीं विना। न च चक्ष्याम्यहं द्रष्टुम्। न च शक्ष्याम्यहं द्रष्टुम्। सुग्रीवं मैथिलीं विना। सुग्रीवं मैथिलीं विना। मय्यगच्छति चेहस्थे। मय्यगच्छति चेहस्ते। धर्मात्मानो महारथौ। धर्मात्मानौ महारथौ। मय्यगच्छति चेहस्थे। मय्यगच्छति चेहस्ते। धर्मात्मानो महारथौ। धर्मात्मानौ महारथौ। न च शक्ष्याम्यहं द्रष्टुम् सुग्रीवं मैथिलीं विना। मय्यगच्छति चेहस्ते धर्मात्मानौ महारथौ। आशयातौ धरिष्येते। आशयातौ धरिष्येते। वानराश्च मनस्विनः। वानराश्च मनस्विनः। आशयातौ धरिष्येते। आशयातौ धरिष्येते। वानराश्च मनस्विनः। वानराश्च मनस्विनः। हस्तादानो मुखादानो। हस्तादानो मुखादानो। नियतो वृक्षमूलिकः। नियतो वृक्षमूलिकः। हस्तादानो मुखादानो। हस्तादानो मुखादानो। नियतो वृक्षमूलिकः। नियतो वृक्षमूलिकः। आशयातौ धरिष्येते वानराश्च मनस्विनः। हस्तादानो मुखादानो नियतो वृक्षमूलिकः। वानप्रस्थो भविष्यामि। वानप्रस्थो भविष्यामि। यदृष्ट्वा जनकात्मजाम्। यदृष्ट्वा जनकात्मजाम्। वानप्रस्थो भविष्यामि। वानप्रस्थो भविष्यामि। यदृष्ट्वा जनकात्मजाम्। यदृष्ट्वा जनकात्मजाम्। सागरानुपजे देशे। सागरानुपजे देशे। बहुमूलफलोदके। बहुमूलफलोदके। सागरानुपजे देशे। सागरानुपजे देशे। बहुमूलफलोदके। बहुमूलफलोदके। वानप्रस्थो भविष्यामि। यदृष्ट्वा जनकात्मजाम्। सागरानुपजे देशे। बहुमूलफलोदके। चितां कृत्वा प्रवेक्ष्यामि। चितां कृत्वा प्रवेक्ष्यामि। समिद्धमरणीसुतम्। समिद्धमरणीसुतम्। चितां कृत्वा प्रवेक्ष्यामि। चितां कृत्वा प्रवेक्ष्यामि। समिद्धमरणीसुतम्। समिद्धमरणीसुतम्। उपविष्टस्य वा सम्यग्। उपविष्टस्य वा सम्यक्। लिङ्गिनं साधयिष्यतः। लिङ्गिनं साधयिष्यतः। उपविष्टस्य वा सम्यग्। उपविष्टस्य वा सम्यक्। लिङ्गिनं साधयिष्यतः। लिङ्गिनं साधयिष्यतः। चितां कृत्वा प्रवेक्ष्यामि। समिद्धमरणीसुतम्। उपविष्टस्य वा सम्यक्। लिङ्गिनं साधयिष्यतः। शरीरं भक्षयिष्यन्ति। शरीरं भक्षयिष्यन्ति। वायसा श्वापदानि च। वायसा श्वापदानि च। शरीरं भक्षयिष्यन्ति। शरीरं भक्षयिष्यन्ति। वायसा श्वापदानि च। वायसा श्वापदानि च। इदं महर्षिभिर्दृष्टम्। इदं महर्षिभिर्दृष्टम्। निर्याणमिति मे मतिः। निर्याणमिति मे मतिः। इदं महर्षिभिर्दृष्टम्। इदं महर्षिभिर्दृष्टम्। निर्याणमिति मे मतिः। निर्याणमिति मे मतिः। शरीरं भक्षयिष्यन्ति। वायसा श्वापदानि च। इदं महर्षिभिर्दृष्टम्। निर्याणमिति मे मतिः। सम्यगाप प्रवेक्ष्यामि। सम्यगाप प्रवेक्ष्यामि। न चेत् पश्यामि जानकीम्। न चेत् पश्यामि जानकीम्। सम्यगाप प्रवेक्ष्यामि। सम्यगाप प्रवेक्ष्यामि। न चेत् पश्यामि जानकीम्। न चेत् पश्यामि जानकीम्। सुजातमूला सुभगा। सुजातमूला सुभगा। कीर्तिमाला यशस्विनी। कीर्तिमाला यशस्विनी। सुजातमूला सुभगा। सुजातमूला सुभगा। कीर्तिमाला यशस्विनी। कीर्तिमाला यशस्विनी। सम्यगाप प्रवेक्ष्यामि। न चेत् पश्यामि जानकीम्। सुजातमूला सुभगा। कीर्तिमाला यशस्विनी। प्रभग्ना चिररात्राय। प्रभग्ना चिररात्राय। मम सीतामपश्यतः। मम सीतामपश्यतः। प्रभग्ना चिररात्राय। प्रभग्ना चिररात्राय। मम सीतामपश्यतः। मम सीतामपश्यतः। तापसो वा भविष्यामि। तापसो वा भविष्यामि। नियतो वृक्षमूलिकः। नियतो वृक्षमूलिकः। तापसो वा भविष्यामि। तापसो वा भविष्यामि। नियतो वृक्षमूलिकः। नियतो वृक्षमूलिकः। प्रभग्ना चिररात्राय। मम सीतामपश्यतः। तापसो वा भविष्यामि। नियतो वृक्षमूलिकः। नेतः प्रतिगमिष्यामि। नेतः प्रतिगमिष्यामि। तामदृष्ट्वा सितेक्षणाम्। तामदृष्ट्वा सितेक्षणाम्। नेतः प्रतिगमिष्यामि। नेतः प्रतिगमिष्यामि। तामदृष्ट्वा सितेक्षणाम्। तामदृष्ट्वा सितेक्षणाम्। यदीतः प्रतिगच्छामि। यदीतः प्रतिगच्छामि। सीतामनधिगम्यताम्। सीतामनधिगम्यताम्। यदीतः प्रतिगच्छामि। यदीतः प्रतिगच्छामि। सीतामनधिगम्यताम्। सीतामनधिगम्यताम्। नेतः प्रतिगमिष्यामि। तामदृष्ट्वा सितेक्षणाम्। यदीतः प्रतिगच्छामि। सीतामनधिगम्यताम्। अङ्गदः सह तैः सर्वैः। अङ्गदः सह तैः सर्वैः। वानरैर्न भविष्यति। वानरैर्न भविष्यति। अङ्गदः सह तैः सर्वैः। अङ्गदः सह तैः सर्वैः। वानरैर्न भविष्यति। वानरैर्न भविष्यति। विनाशे बहवो दोषा। विनाशे बहवो दोषा। जीवन् भद्राणि पश्य। पश्यति। जीवन् भद्राणि पश्यति। विनाशे बहवो दोषा। विनाशे बहवो दोषा। जीवन् भद्राणि पश्यति। जीवन् भद्राणि पश्यति। अङ्गदः सह तैः सर्वैः वानरैर्न भविष्यति। विनाशे बहवो दोषा। जीवन् भद्राणि पश्यति। तस्मात् प्राणान् धरिष्यामि। तस्मात् प्राणान् धरिष्यामि। ध्रुवो जीवति सङ्गमः। ध्रुवो जीवति सङ्गमः। तस्मात् प्राणान् धरिष्यामि। तस्मात् प्राणान् धरिष्यामि। ध्रुवो जीवति सङ्गमः। ध्रुवो जीवति सङ्गमः। एवं बहुविधं दुःखम्। एवं बहुविधं दुःखम्। मनसा धारयन्मुहुः। मनसा धारयन्मुहुः। एवं बहुविधं दुःखम्। एवं बहुविधं दुःखम्। मनसा धारयन्मुहुः। मनसा धारयन्मुहुः। तस्मात् प्राणान् धरिष्यामि। ध्रुवो जीवति सङ्गमः। एवं बहुविधं दुःखम् मनसा धारयन्मुहुः। नाध्यगच्छत्तदा पारम्। नाध्यगच्छत्तदा पारम्। शोकस्य कपिकुञ्जरः। शोकस्य कपिकुञ्जरः। नाध्यगच्छत्तदा पारम्। नाध्यगच्छत्तदा पारम्। शोकस्य कपिकुञ्जरः। शोकस्य कपिकुञ्जरः। ततो विक्रममासाद्य। ततो विक्रममासाद्य। ततो विक्रममासाद्य। ततो विक्रममासाद्य। धैर्यवान् कपिकुञ्जरः। धैर्यवान् कपिकुञ्जरः। ततो विक्रममासाद्य। ततो विक्रममासाद्य। धैर्यवान् कपिकुञ्जरः। धैर्यवान् कपिकुञ्जरः। नाध्यगच्छत्तदा पारम् शोकस्य कपिकुञ्जरः। ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः। रावणं वा वधिष्यामि। रावणं वा वधिष्यामि। दशग्रीवं महाबलम्। दशग्रीवं महाबलम्। रावणं वा वधिष्यामि। रावणं वा वधिष्यामि। दशग्रीवं महाबलम्। दशग्रीवं महाबलम्। काममस्तु हृता सीता। काममस्तु हृता सीता। प्रत्याचीर्णं भविष्यति। प्रत्याचीर्णं भविष्यति। काममस्तु हृता सीता। काममस्तु हृता सीता। प्रत्याचीर्णं भविष्यति। प्रत्याचीर्णं भविष्यति। रावणं वा वधिष्यामि। दशग्रीवं महाबलम्। काममस्तु हृता सीता। प्रत्याचीर्णं भविष्यति।